अथ 34 सर्गः। अथ ताम् जातसन्तापाम् तेन वाक्येन मोहिताम् सरमाह्लादयामास महीम् दग्धामिवाम्भसा। ततस्तस्याहितम् सख्याश्चिकीर्षन्ती सखीवचः। उवाच काले कालज्ञा स्मितपूर्वाभिभाषिणी उत्सहेयमहम् गत्वा त्वद्वाक्यमसि ते क्षणे। निवेद्य कुशलम् रामे प्रतिच्छन्ना निवर्तितुम् न हि मे क्रममाणाया निरालम्बे विहायसि। समर्थो गतिमन्वेतुम् पवनो गरुडोऽपि वा। एवम् ब्रुवाणाम् ताम् सीता सरमामिदमब्रवीत् मधुरम् श्लक्ष्णया वाचा पूर्वशोकाभिपन्नया। समर्था गगनम् गन्तुमपि च त्वम् रसातलम् अवगच्छाद्य कर्तव्यम् कर्तव्यम् ते मदन्तरे। मत्प्रियम् यदि कर्तव्यम् यदि बुद्धिस्थिरा तव ज्ञातुमिच्छामि तम् गत्वा किम् करोतीति रावणः। स हि मायाबलः क्रूरो रावणः शत्रुरावणः। माम् मोहयति दुष्टात्मा पीतमात्रेव वारुणी। तर्जापयति माम् नित्यम् भर्त्सापयति चासकृत्। राक्षसीभिः सुघोराभिर्यो माम् रक्षति नित्यशः। उद्विग्ना शङ्किता चास्मि न स्वस्थम् च मनो मम। तद्भयाच्चाहमुद्विग्ना अशोकवनिकाम् गता। यदि नाम कथा तस्य निश्चितम् वापि यद्भवेत् निवेदयेथाः सर्वम् तद्वरो मे स्यादनुग्रहः। साप्येवम् ब्रुवतीम् सीताम् सरमामृदुभाषिणी। उवाच वदनम् तस्या स्पृशन्ती बाष्पविक्लवम्। एष ते यद्यभिप्रायस्तस्माद्गच्छामि जानकी। गृह्य शत्रोरभिप्रायमुपावर्तामि मैथिली। एवमुक्त्वा ततो गत्वा समीपम् तस्य रक्षसः। शुश्रावकथितम् तस्य रावणस्य समन्त्रिणः। सा श्रुत्वा निश्चयम् तस्य निश्चयज्ञादुरात्मनः। पुनरेवागमत्क्षिप्रमशोकवनिकाम् शुभाम्। सा प्रविष्टा ततस्तत्र ददर्श जनकात्मजाम्। प्रतीक्षमाणाम् स्वामेव भ्रष्टपद्मामिव श्रियम्। ताम् तु सीता पुनः प्राप्ताम् सरमाम् प्रियभाषिणीम्। परिष्वज्य च सुस्निग्धम् ददौ च स्वयमासनम्। इहासीना सुखम् सर्वमाख्याहि मम तत्त्वतः। क्रूरस्य निश्चयम् तस्य रावणस्य दुरात्मनः। एवमुक्ता तु सरमा सीतया वेपमानया। कथितम् सर्वमाचष्ट रावणस्य समन्त्रिणः। जनन्या राक्षसेन्द्रो वै त्वन्मोक्षार्थम् बृहद्वचः। अतिस्निग्धेन वैदेहि मन्त्रिवृद्धेन चोदितः। दीयतामपि सत्कृत्य मनुजेन्द्राय मैथिली। निदर्शनम् ते पर्याप्तम् जनस्थाने यदद्भुतम्। लङ्घनम् च समुद्रस्य दर्शनम् च हनूमतः। वधम् च रक्षसाम् युद्धे कः कुर्यान्मानुषो युधि। एवम् समन्त्रिवृद्धैश्च मात्रा च बहुबोधितः। न त्वामुत्सहते मोक्तुमर्थमर्थपरो यथा। नोत्सहत्यमृतो मोक्तुम् युद्धे त्वामिति मैथिली। सामात्यस्य नृशंसस्य निश्चयो ह्येष वर्तते। तदेषा सुस्थिरा बुद्धिर्मृत्युलोभादुपस्थिता। भयान्न शक्तस्त्वाम् मोक्तुमतिरस्तः संयुगे। राक्षसानाम् च सर्वेषामात्मनश्च वधेन हि। निहत्य रावणम् सङ्ख्ये सर्वथा निशितैः शरैः। प्रतिनेष्यति रामस्त्वामयोध्यामसि ते क्षणे। एतस्मिन्नन्तरे शब्दो भेरीशङ्खसमाकुलः। श्रुतो वै सर्वसैन्यानाम् कम्पयन् धरणीतलम्। श्रुत्वा तु तम् वानरसैन्यनादम् लङ्कागता राक्षसराजभृत्याः। हतौजसो दैन्यपरीतचेष्टा श्रेयो न पश्यन्ति नृपस्य दोषात्। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 34 सर्गः।